उद्दीप्यज्जारवेदो भग्धन्निर्दिम्मम पशोरुक्यमक्यमापह जीवनञ्जरिशोरिजा ज्योतिष्पदीन्द्वासारयामि ज्योतिष्कृतन्द्वासारयामि ज्योतिष्कृतन्द्वासारयामि भास्पदीन्द्वासारयामि मल्मलाभवन्दीन्द्वासारयामि दीप्यमानान्द्वासारयामि जगज्योतिरूपान्द्वासारयामि दीपादिष्टदेवताभ्यो नमो नमः। एते गन्धाशुष्पदोपदीपोत्तर्यादिवृणार्तिलङ्काराः सर्वोपचारां समर्पयामि। ओम श्री गोविंद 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 श्री महाविष्णुआग्नेया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवार्ते श्री श्वेतवराहकल्पे वैवस्वरमन्वन्तरे कलियुगे प्रथमे पारे जम्बोद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गकृष्णा गोदावर्योर्मध्यदेशे अस्मिन् वर्तमानव्यावहारिक चान्द्रमानेन श्रीप्रभासिंवत्सराणां मध्ये श्रीक्रोधिनाम संवत्सरे चालू शुभदिनोऽद्यवासरा शुभवासरे शुभनक्षत्रे शुभयोग शुभकर्णये पुङ्गणवेनुष्टायां स्यां शुभदिनोऽस्य श्रीभगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनां जगदक्षिणात्तमोदीनस्य श्रीभूनीलालर्मेल् मंगा पद्मावती नायिका समेत वेङ्कटेश्वरस्वामि कृपया अस्य भक्तस्य यजमानस्य गोत्रोद्भवस्य भक्तमर्षिगोत्रोद्भवस्य यजमानस्य नामरेयस्य त्रिनाथरावनामरेयस्य धर्मपत्न्याः विजयलक्ष्मीनामरेयस्य कुन्दना नामरेयस्य एतेषां सा कुटुम्बानाम् अनिलकुमार नामरेयस्य मार्गलगोत्रोद्भवस्य अनिलकुमार नामरेयस्य शिल्पा नामरेयस्य अजयकुमार नामरेयस्य अन्वेश कुमार नामरेयस्य अक्षय कुमार नामरेयस्य सा कुटुम्बानां गोत्रोद्भवस्य राजेश नामरेयस्य अपर्णा नामरेयस्य शान्वी नामरेयस्य आसिया नामरेयस्य एतेषां सह कुटुम्बानां एके एंटरटेनमेंट्स नामरेयस्य प्रोडक्शन नंबर 3 नामरेयस्य एतेषां सह कुटुम्बानां आसिया मूवीज नामरेयस्य सह कुटुम्बानां अय्य చెప్పండి मम अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य अभिवृद्ध्यर्थम आध्यात्मिक आदि दैविक आदि भौतिक तापत्रय निवारण अर्थम राजद्वारे राजमुखे सर्वदा मम आस्या मूवीज नामकायाः एके एंटरटेनमेंट्स संदीप किशन 30 नामकायाः दिन दिन अभिवृद्ध्यर्थम सकल कार्य दिग्विजयता सिद्ध्यर्थम अप्राप्य लक्ष्मी प्राप्त्यर्थम प्राप्य लक्ष्मी स्थिरनिवास सिद्ध्यर्थम अद्य मूवी नूतन चलचित्र दिग्विजयता सिद्ध्यर्थम पूजाख्यम अहम करिष्ये। तदंगत्वेन कलशाराधनं च करिष्ये। कलशं गन्धपुष्पाक्षतैरभ्यच्च ओम कलशस्य मुखे विष्णुः कंठे रुद्रः समाश्रितः मूले दत्तसदो ब्रह्म मध्यमात् गणाः स्मृताः कुक्षौ सागरा सर्वे सप्तद्वीपावसुन्धराः ऋग्वेदो यजुर्वेद सामवेदोऽक्षरधर्मणः अंगै च सर्वे कलशाम्बुसमाश्रिताः आपोवाजगुं सर्वं विश्वाभूतान्यापः प्राणावापः पशवापो नमापो अमृतवापः सम्राडापो विराडापः स्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो यजोगुष्यापः सर्वा देवतापो भूर्भुवस्वरापवो गंगे जमुने जैवा गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु आयान्तु महागणपति पूजार्थं दुर्दक्षेकारकाः देवम् आत्मानं प्रोक्ष्य अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवा यस्मरेत् पुण्डरीकाक्षं दवाच्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। गणपतिगं हवामहे कविं कवीनामुपमस्य वस्तवं ज्येष्ठराजं ब्रह्मणस्पदानशृण्वन्नोतिभिः सीदसादनम् ओम शिवन्नमो व्रातवते नमो गणपते नमः प्रमदपते नमस्ते अस्तु लंबोदराय गदन्ताय विघ्न विनाशने शिवसुताय
श्री वरदमूर्तये नमो नमः श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि हेमरत्नकलिमां समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकेण स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थम् उपवेदार्थं च अक्षतां समर्पयामि दिव्यश्रीचन्दनं समर्पयामि द्वारानुराधरजा नित्यपुष्टाङ्गरीषिणी ईश्वरी सर्वभूतानां दामि होमक्वये हरिद्राचूर्णं समर्पयामि कुङ्कुमादिफलमर्पयामि पूजयामि ॐ गणेशाय नमः ओम गणनाथाय नमः ओम विघ्नराजाय नमः शिवाय नमः ओम दैमातुराय नमः ओम युगाय नमः ओम सुमुखाय नमः ओम सुप्रतिष्ठिताय नमः ओम सुमुखाय नमः एकदन्ताय नमः ओम कपिलाय नमः ओम गजकन्निकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम गणाधिपाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम फालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वाभीष्टफलप्रदाय नमः सपरिवारसीमते श्रीमन्महागणाधिपतये नमः धूपमाघ्रापयामि नानागन्धं दहाघ्रेयदेवानां धूपोऽयं प्रतिगुह्यताम् प्रत्यक्षदीपं दर्शयामि ओमुद्दीप्य सुजातवेदो भग्धन्दुर्दिममाभयोगश्चमह्यमावह जीवनं जदिशो दश आचमनि समर्पयामि यदा भागतः अत्यन्तपुत्रकौदौर्णधुष्मत्तदा अत्यध प्राच्यदा प्रोक्ष्या परशिच्या यदा भागतः काश्मीरफलं निवेदयामि गुणखण्ड निवेदयामि ॐ हम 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 ओ अपानाय स्वाहा ओम यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा उत्तराभोधं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षाल समर्पयामि ताम्बूलं समर्पयामि सुवर्णपुष्पः दक्षिणां च समर्पयामि यथा मङ्गलनीराजनम् ओम नमो व्रातपते नमो गणपते नमः प्रभदपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्न विनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हिरण्यपात्रमधो पूर्णदधादिमधव्योसानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आयुस्तेजो ददाति मंगलम विष्णुरूपाय मंगलम वेत्रवाणे सूत्रवच्चा समेताय विश्वक्सेनाय मंगलम चित्रमाच्छादयामि जामलाभ्यां विजयामि गीतं श्रावयामि मूषिकानारोहयामि वर्णश्रुति वमत्याच मडया त्वामवस्त्रादिके तत्त्वायामि प्रमाणवनमहर्षदाजास्तेजवद् अहेनमानो वर्णेन बोध्यं प्रमाणाय प्रमोषे वर्णान्तर्यामिन् भगवन् पुण्डरीकाक्षमावाहयामि स्थापयामि पूजयामि वर्णान्तरि कलशंपयन वेणि वर्णान्तर्यां भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि अर्घ्यं समर्पयामि ॐ लक्ष्मीं क्षीरसमुद्राजनयां श्रीरङ्गधामेश्वरीं दादीभूतमस्तरेवलितां लोकैकदीपाङ्कुरां श्रीमन्वन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां द्वां दैलोक्यकुटुम्बिनीन्द्रविदां वन्दे मुकुन्दप्रियां चित्तलक्ष्मीर्मोक्षलक्ष्मी श्रीलक्ष्मी सरस्वती श्रीलक्ष्मीरुलक्ष्मीश्च सन्नामम सर्वदा महालक्ष्मी महाध्यायामि ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि ओम प्रणो देवी सरस्वती वाजे ओम अग्निर्नपारकृत्तिका नक्षत्रं देवमिन्द्रियं इदमाधां विचक्षणं हविराजं जुहोतना यस्य वान्निरस्मयो यस्य केतवः यस्य मा विश्वा भुवनानि सर्वा कृत्तिकाभिर्विदं वदामः नो देवस्त्विते ददातो अतः सुब्रह्मण्यस्वामिने नमः सुब्रह्मण्यस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि आसनार्थं पुष्पाणीं समर्पयामि नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मादित्यमृतं वच्मि सत्यं वच्मि अवत्वं माम् अवतारं नवश्रोतारं नवदातारं नवधातारं नवानुचारोपदिष्टमभिश्चात्तावोत्तरात्ता नमो व्रातपतये नमो गणपतये नमो प्रभवतये नमस्ते अस्तुलम्बोदराय गरुडाय विघ्ननाशने शिवसुताय वरदमूर्तये नमो नमः श्रीमहागणाधिपतये नमः ध्यायामि आवाहयामि
आसनार्थं पुष्पाणीं समर्पयामि। ओम प्रणो देवी सरस्वती वाजभिर्वाजिनीमती धीनामभित्रियवदोषि महासरस्वत्यै नमः। ध्यायामि ध्यानमर्पयामि आवाहयामि। मनोजवं मानदुल्यवेगं जेन्द्रियमुद्धिमतां वरिष्ठं वादात्मजं वानरयोधमुख्यं श्रीरामदूतं जरदानमामि। बुद्धिर्मनोधि निर्भयत्वमरोगितः अजाड्यं वाक्पटुत्वं भवेत्। आञ्जनेय स्वामिने नमः। ध्यायामि ध्यानं समर्पयामि। नीलां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। गुणाहि गुणवती रविराधिपत्ये वयस्पतिर्निराजानोऽस्तु धुमादिशां विष्णुपत्ये घोरास्ते जानादः सोया मनोता इष्टमदिर्मादरिश्वोदवायुस्तन्धुवाना वादाभिनो गुणन्दो इष्टम्बो दिवोदरणपृथिव्यास्के जाना जगतो विष्णुभक्तिनी। प्रणो देवी सरस्वती वाजेभिर्वाजिनीमती धीनामभित्रियवदो। श्री महासरस्वतीम् आवाहयामि स्थापयामि पूजये। ओम विष्णोर्नगं वीर्याणि प्रवादं जपादिवानि मेरागं योस्कभादुत्तरगं वनस्थं विचक्रबाणश्रेधोरगायो विष्णोरराणमदि विष्णो पुष्ठमदि विष्णो सत्रे त्वा विष्णो चोरदे विष्णो ध्योमदि वैष्णवदि विष्णवे त्वा। निनावेङ्कटेशं ननादो ननारसरावेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रजीर प्रजीर प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवदे धीनामभित्रियवत् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकारं विद्यानां हयग्रीवं वा लक्ष्मी ब्रह्मणे नमः। लक्ष्मी अयवदनस्वामिने नमः। ध्यायामि ध्यानं समर्पयामि। आसनार्थं पुष्पाणीं समर्पयामि। आवाहिता देवताभ्यो नमो नमः। प्रोक्ष्या परहिच्या ओम शोषयामि दाहयामि प्लावयामि अमृतीकरोमि। ओम आवाहिता देवताभ्यो नमो नमः। ओम विकृत्येन ओम आवाहिता देवताभ्यो नमः। हस्तयोः अर्घ्यं समर्पयामि। पादयोः पाद्यं समर्पयामि। मुखे आगमनीयं समर्पयामि। औपचारिकेण स्थानं समर्पयामि। स्थानानन्तरं आगमनीयं समर्पयामि। वस्त्रार्थम् उपवेदार्थं च अक्षतां समर्पयामि। ओम हिरण्यवर्णां हरणीं सुवर्णयगस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम्। अश्वपूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रेर्मा देवी जुषतां। कामदोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां दामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसाज्ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमेघं जरणमहं प्रपद्ये। आदित्यवर्णे तपदोऽसि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च वाक्या लक्ष्मीः। उपैतुमां देवदगः कीर्तिश्च मणिनाथः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। स्तुतिपादामलां ज्येष्ठामलक्ष्मीर्नादयाम्यहम्। अभूजमसमूर्धुञ्ज सर्वाणिर्नुत मे गृहात्। गन्धद्वारान्तुराधर्षां नित्यपुष्टाङ्गरीशिनीम् ईश्वरीं सर्वभूतानां दामिहोपक्वये श्रियं। मनसः काममाकोतिं वाजः पशूनां रूपपन्नस्य मयिश्रीश्रियतां नितः। कर्दमेन प्रजा भूतामयि सम्भव कर्दमा श्रियं वादय मे कुले मातरं पद्मवाणीं। सिद्धानि क्लीदवस मे गृहे निजदेवीं मातरं श्रियं वादय मे कुले। आर्द्रां पुष्करणे पुष्टिन्दुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः। आर्द्रां यष्कर्णीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः। तां मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूदङ्गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। ओम यशुजिह्वेदो भूत्वा जुहुयादाज्यमन्वहम्। श्रियः पञ्चदशञ्चसीकावः सततं जपेद। आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः। उषयस्ते त्रयः पुत्राः स्वयं देवी देवता। पद्माणे पद्मगौरो पद्माक्षी पद्मसम्भवे। त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्।
अश्वदाय च गोदायि धनधाय महाधने केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम मोक्षदाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमः ओम प्रकृत्यै नमः ओम निकृत्यै नमः ओम विद्यायै नमः ओम सर्वभूतहितप्रदायै नमः ओम वृद्धायै नमः ओम विभूत्यै नमः ओम दुर्भ्यै नमः ओम परमात्मिकायै नमः ओम वाचे नमः ओम पद्मालयाय नमः ओम पद्मायै नमः ओम शुचये नमः ओम स्वाहायै नमः ओम सुधायै नमः ओम सुधायै नमः ओम धन्यायै नमः ओम हिरण्मये नमः ओम लक्ष्मी नमः ओम नित्यविष्टायै नमः ओम विभावर्ये नमः ओम नित्यै नमः ओम दीप्त्यै नमः ओम दीप्तायै नमः ओम सदायै नमः ओम सुधारण्ये नमः ओम कमलायै नमः ओम कान्तायै नमः ओम क्षीरारघवाय नमः ओम घावराय नमः ओम बुद्धये नमः ओम अनघाय नमः ओम हरिवल्लभाय नमः ओम अशोकाय नमः ओम अमृताय नमः ओम दीप्ताय नमः ओम लोक विनाशिन्ये नमः ओम धर्मजयाय नमः ओम करुणाय नमः ओम लोकमात्रे नमः ओम पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षी नमः ओम पद्मसुन्दर्ये नमः ओम पद्मोद्भवाय नमः ओम पद्मभगे नमः ओम पद्मनाभप्रियाय नमः ओम रमाय नमः ओम पद्ममालाधराय नमः ओम देव्यै नमः ओम पद्मिन्ये नमः ओम पद्मगन्धिन्ये नमः ओम पुण्यगन्धाय नमः प्रसन्नाय नमः प्रसादारुख्ये नमः प्रभाय नमः ओम चन्द्रवदनाय नमः चन्द्राय नमः ओम चन्द्रसहोदर्ये नमः ओम चतुर्भुजाय नमः चन्द्ररूपाय नमः ओम इन्दिराय नमः इन्दुशीतलाय नमः आह्लादजनन्ये शिवाय नमः नमः ओम सत्ये नमः ओम लाये नमः विश्वजनन्ये नमः ओम पुष्ट्ये नमः ओम दारिद्र्यनाशिन्ये नमः ओम प्रतिष्करण्ये नमः ओम शान्ताय नमः शुक्लमाल्याम्बराय नमः दयेन भास्कर्ये नमः प्रज्वलयाय नमः ओम वरारोहाय नमः यस्मिन्ने नमः सुन्दराय नमः उदाराङ्गाय नमः हरण्ये नमः ओम धनधान्यकर्ये निधये नमः ओम श्रेण सौम्याय शुभप्रदाय रूपवेशमगदानन्दाय नमः वरलक्ष्मी नमः वसुप्रदाय नमः ओम शुभायज्ञप्राकाराय नमः समुद्रतनयाय नमः ओम जयाय नमः ओम मंगलाय नमः ओम देव्यै नमः ओम विष्णुवक्षस्थलस्थिताय नमः विष्णुपत्नीसन्नाक्षी नमः ओम नारायण समासधर्मदारिद्र्य ध्वंसिन्ये नमः देव्यै नमः सर्वोपद्रववारिण्यो नमः गाय ब्रह्म विष्णु शिवात्मिकाधिकारके संपन्नाय नमः भुवनेश्वर्यै नमः ओम श्री महालक्ष्मी देव्यै नमः नानागन्धाग्रेवदेवानां धूपोऽयं प्रतिगृह्यताम् प्रत्यक्षदेवं दन्दर्शयामि दीप्य सुजातवेदो भग्धनुर्ममापजोगश्च मह्यमामह जीवनं जदिशो दशः श्रीयाजनो गृहे लक्ष्मीराष्ट्रस्यामघे दजामाहतगुं दजामसि धूपदीपानन्दसिद्धात्मनि समर्पयामि यदा भागजः जीवनं जरिशोरिषा साक्षात् प्रत्यक्ष दीपं सन्दर्शयामि धूपदीपानन्दलं नाना कोब्रकाई ओम या फलनेर्या फलापुष्पायास्तपुष्पणेः प्रचोदास्तान वञ्चन्त्वगुं वसः ओम विष्णोर्नुकं वीर्याणि प्रवोचं यत्पार्थिवानि विमवेरजागुं प्रियो अस्तभाय सरस्तं विचक्रमाणस्त्रेदोरुगाय विष्णोरदाटवसि विष्णो पृष्ठवसि विष्णो चप्रे स स्योरसि विष्णो ध्रुववसि वैष्णवसि विष्णवे त्वा तदस्य प्रेमविवादो अस्यां नरो यत्र देवयुवो वरन्दे उरुक्षुतिगुं सुजनिमातकार देव प्रतिवीमयतयेतां दक्षिणे त्वेषगुगस्य सविरस्रानातो देव अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामविहीनं विष्णुर्विचक्रमे त्रेधानदेवदं दमूढमस्य वागुं धुरे ओम पृथिवी शान्तासाग्निनाशां दासामे शान्तासुजुगुं समयतो अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं सुजुगुं समयतो जौश्शान्तादादित्येन शान्तासामे शान्तासुजुगुं समयतो पृथिवी शान्तिरन्तरिक्षगं शान्तिर्जौश्शान्तिर्शान्तिः
ब्राह्मणशान्ति अश्वशान्ति पुरुषशान्ति ब्रह्मशान्ति ब्राह्मणशान्ति शान्ति देवशान्ति शान्तिर्मेस्तु शान्तिः शान्त्याधर्मशान्त्यामख्यन्ति पदे चतुष्पदे शान्तिर्मे अस्तु शान्तिः ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः तिरङ्गैः सुवागुं दस्तरोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओम शान्ति शान्ति शान्तिः ओम नमो ब्रह्मणे नमोऽस्त्वग्नये नमः पृथिव्यै नमोषधीभ्यः नमो वाजे नमो वाजस्पदे नमो विष्णवे भदे करोमि ओम शान्ति शान्ति शान्तिः नमो वाजे याचोदिता याचा स्वस्ति वाचे नमो नमो वाचे नमो वाचस्पदे नमः मन्त्रकृभ्यो मन्त्रपदिभ्यो मामामृषयो मन्त्रकृतो मन्त्र पतयः पराधुन्महामृषेन् मन्त्रकृतो मन्त्रपतेन् परादां वैश्वदेवी ओम मातश्वासन्नस्तपदसूर्यः अहानिजम्भबन्धु नस्य गोम्रात्रिः प्रतिधीयताम् शमुजानो विच्छलशमादित्य उदेतु नः ओम अच्युत प्रार्चत प्रियमेधास अर्चुतार्चुतन्दपत्रका उदवरुणदुष्टर्चत अर्चुत प्रार्चत प्रार्चत प्रियमेधास अर्चुतार्चुतन्दपत्रका उदपूर्णदुष्टर्चितार्चित प्रार्चताया फलनेर्या सुवासुवासाः पर्वीदागात उश्रेयान् भवति जायमानः दन्धीराजः कवय उन्नयन्ति स्वाधियो मनसा देवयन्तः ओम नीलां देवीकुं शरणमहं प्रपद्ये सुतरसितरसे नमः गृणाहि गुरुवतीरधिराधिपत्यै पयस्वतीरन्धिराजानोऽस्तु बाबू తీసే అయిపోయిందండి తీసే ఉన్నారా नीलां देवीकुं शरणमहं प्रपद्ये सुतरसितरसे नमः गृणाहि गुरुवतीरधिराधिपत्यै पयस्वतीरन्धिराजानोऽस्तु विष्णुवत्यगोरास्तेजाना श्रेयजानासहितो मनुता इष्टम्बो दिवारण पृथिव्यास्येजाना तो विष्णुपत्नीं महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम विष्णोर्गं वीर्याणि प्रबोधम्य पार्थिवानि विमेरजागं दियोस्कमाणश्रेदोर्गाय अच्युत प्रार्चत प्रियमेधास अर्चुत अर्चुतन्दपत्रका उतपूर्णदुष्ट्वर्चुत प्रार्चत याः फलनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिर्प्रचोदास्तान उञ्चन्त्वकुम्भसः या फलनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिर्प्रचोदास्तान मुञ्चन्त्वकुम्भसः ओम युवासवासा पर्वीदागात् उश्रेयान् भवति जायमानः दन्धीराजः कवच उन्नयन्ति स्वाधियो मनसा देवयन्तः
ग्रीष्मो हेमन्त उदनो वदन्तश्च तद्वरुषा सुविदन्नो अस्तु तेषां मतो नागं सदशारदानान् निवादयेषामभये स्याम या फलनेर्या फला पुष्पायाश्च पुष्पिणीः प्रचोदास्तानो मुञ्चन्वगुंवतः या फलनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिर्प्रचोदास्तानो मुञ्चन्वगुंवतः నానా తీసే పక్క తీసే फला पुष्पायाश्च पुष्पिणीः बृहस्पतिर्प्रचोदास्तानो मुञ्चन्वगुंवतः నాన్న తీసేనా यदा भाजः मधुराणि निवेदयामि प्रोक्ष्य परहिच्य ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ओम देवसत्पाशविदुप्रसवेश्विनोर्बाहुभ्यां गोष्ठोस्ताभ्यां मादधे ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि उत्तरा भोजनं समर्पयामि हस्तो वृक्षालयामि पादो वृक्षालयामि ताम्बूलार्ते पुष्पाणीं समर्पयामि मङ्गलमहनीराजनदीपं सन्दर्शयामि ओम हिरण्यपात्रं मधो पूर्णं दधाति मधव्योसानीति एकधा ब्रह्मणोपहरति एकधैव यजमानाजुस्तेजो दधाति धियः कान्दाय कल्याणधेयेत्थिनः श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् ओम नमो भ्रातपतये नमो गणपतये नमः प्रभुपतये नमस्ते लम्बोदराय गगनदाय विघ्नविनाशिने युधाय वरदमुहूर्तये नमो नमः लक्ष्मीं क्षीरसमुद्रदारिधयां श्रीरङ्गधामेश्वरीं दासीभूतवत्सले वनितां लोकैकदीपाङ्कुरां श्रीमन्नन्दकटाक्षलब्धविभवं ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां लक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती लक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा राङ्कुजौ पाशमभीतिमुद्राङ्करैर्वहन्तीं कमलाधनस्थां बालकोटिप्रतिभा नेत्रां भजेऽहमम्बाजगदीश्वरीन्द्राम् ॐ मन्त्रपुष्पान् समर्पयामि मन्त्रहीनं क्रियाहीनं पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वै अग्निरायतनम् आयतनवान् भवति मूल प्रश्न यानि गानि च पापानि जन्मान्तर्गतानि जातानि तानि प्रदक्षिणेवत्सुरेवये पापोऽहं पापकर्महं पापात् पापावसम्भवादाशमाकमया देवाशरावत्सलान्यदा जगन्नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन आत्मप्रदक्षिण नमस्कारां समर्पयामि
అది కొబ్బరికాయ ప్లేట్ తీసుకురా, రాయి తీసుకురా. కొబ్బరికాయ ప్లేట్ తేనా, కొబ్బరికాయ ప్లేట్ అన్న ఒక ఉత్తరం తీసుకొని కన్ను తీసుకున్నా. కొబ్బరికాయ నాన్న తొందరగా బుజ్జగా కొబ్బరికాయ. ఓం అచ్యుత ప్రార్చత ప్రియమేధాస అర్చుతార్చుదంతపుత్రకా ఉతవరుణ దుష్టార్చుతార్చుత ప్రార్చత ఇమం వస్త్రాణి వసావధారేయోరుచ్ఛిద్ర వందవావు సర్గాః అవాదనదు విశ్వాని విశ్వార్తేన మిత్రావృణ యా ఫలనీర్యా ఫలా పుష్పా యాస్త పుష్పిణీః బృహస్పతిర్ప్రచోదాస్తానో పుంచన్వగం వసః. ఇగో 4 కొబ్బరికాయ కొబ్బరికాయ కొబ్బరికాయ. ఫలనీర్యా ఫలా పుష్పా యాస్త పుష్పిణీః బృహస్పతిర్ప్రచోదాస్తానో ముంజన్వగం వసః. ఓం అచ్చద ప్రాచ్చద ప్రేమేణ దోచ్చద చంద్రపుత్రకా ఉదవర్ణ దుష్వచ్చద అచ్చద ప్రాచ్చద. యువాసవాదాః పర్వీదాగాచ్చ ఉశ్రేయాన్ భవతి జాయమానః దంధీరాజः కవచ ఉన్నయందే స్వ ధియో మనసా దేవయంతః. తప్పకుండా సంతోషం. ఇవ్వండి. అచ్చద ప్రాచ్చద ప్రియమేధా దోచ్చద చంద్రపుత్రకా దుష్మచ్చద అచ్చద ప్రాచ్చద. ఓం ధ్రువందే ధ్రువం దేవో బృహస్పతిః ధ్రువం దైంద్రస్యాగ్నిశ్వరాశ్రం ధారయతాన్ ధ్రువం హవిషా తస్మై దేవాధిబ్రువన్ను అయం చ బ్రహ్మణస్పతిః. తథాస్తు. ధ్రువం ఓం శతమానం భవతి తథాయ పురుషశ్రేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిరిష్ఠతి. రోచనో రోచమాన శోభన శోభమాన కళ్యాణ సకల కార్య దిగ్విజేత ఆనుకూల్యత ఫల సిద్ధిరస్తు. ధ్రువందే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువం దైంద్రస్తాగ్నిస్తరాష్ట్రం ధారయతాం ధ్రువం ధ్రువం ధ్రువేణ అభిషా తస్మై దేవా అభిబ్రువన్న అయం చ బ్రహ్మణస్పతిః.
అనిల్ గారు అనిల్ గారు ఫస్ట్ డైరెక్ట్ టైం అవుతుంది. ఓం పలనేర్యాపలా ఓం హిరణ్యపాత్రం మదో పూర్ణం దదారి సానేదే ఏకరా బ్రహ్మణో భారతే ఏకరై వైజమానాయుస్తేరో దదాది సంభ్రాజం జవిర అభిశ్రీర్యతమో గృహే లక్ష్మీరాష్ట్రస్య యాముకేతయ మాసకం సృజామసి గట్టి కొట్టు పొజిషన్ కాదు వెళ్తే వాళ్ళు చేతులు ఎత్తేస్తారు రాదు వాళ్ళు పైకి ఎట్లా ఎత్తుతారు అంతే మరి ఆ టైంలో మొత్తం ఎండ మీద తిరగాలి. ఇది ఎవడొస్తుంది ఇది పోతుంది ఎత్తితే పోతుంది ఆల్రెడీ అయిపోయింది కదా. ఇది ఒక్కడే కొట్టి ఎవరు ముక్కన్నాక మనిషి అన్నాక తుమ్ముతారు అంటే సందర్భం కాదు. సామాన్ వస్తుంది. సామాన్ దీంట్లో ఉందిలే, నువ్వు తప్పుకో ఎవరు కొంచెం వాళ్ళ ఫ్రేమ్ ఉంది హీరోది అటులో అటులో తీసుకోండి మీకు
వన్ ఉంది చూసుకోండి. బ్లింక్ అవుతూనే ఉందంట. చేసుకెళ్ళి సెన్సార్లు పడుతుంది. అది ఏం కదిలేస్తున్నాం, కదిలియట్లేదు కదా మనం అసలుకి. ఇప్పుడు ఇప్పుడు బ్లింక్ అవుతుందా అడుగమ్మా. ఇప్పుడు అన్నా ఓకేనా? ఒకసారి చూస్తాను. ఒక్కనే కొంచెం కొంచెం లాన్ కొంచెం వెనకాల కెమెరా పెట్టాను. పోయారా వాళ్ళు? అరే పోయారు కదా. కొంచెం ఇటు వచ్చి నువ్వు వచ్చేసి లైట్ వద్దు, లైట్ వద్దు.